श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तर्गतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये विराटपर्वकथानिरूपणं नाम त्रयोविंशोऽध्यायः। नारायणानुग्रहतो यथावन्निस्तीर्यतान् द्वादशाब्दान् वनेते विसृज्य च ब्राह्मणादीन् सधौम्यानज्ञातवासाय ततो मनो दधुः। गत्वा विराटस्य पुरीन्निधाय हेतिः शम्याञ्छन्नरूपा बभूवुः। यतिः सूदः सूतवेषो गोपो गन्धकर्त्री च जाताः। सर्वे विराटं ययुरत्र देववत्सम्भावितास्तेन शुभोरुलक्षणाः। युधिष्ठिरस्यैव शुश्रूषणन्ते चक्रुर्हृदा वासुदेवस्य नान्यत्। परपाको गृहस्थस्य क्षत्रियस्य विशेषतः न योग्य इति सूदस्य बभ्रेवेषं वृकोदरः। वैदिकव्यवहारेषु ज्ञानाधिक्यप्रसिद्धितः जानीयुर्भीम इत्येव सूदवेषस्ततोऽभवत्। स्वीयं वेदविदां सर्वं देवेशानां च किं पुनः अतस्तेऽन्याश्रयन्नैव चक्रुस्वबलसंश्रयात्। शापादेवार्जुनः षण्डवेषो भून्नकुलस्तथा क्षत्रियानन्तरत्वात्तु सूतजातेस्तथाभवत्। सूतस्यानन्तरत्वात् तु वैश्यजातेस्तथाभवत्। सह देवो वैश्यजातिर्गोपालस्तेषु चोत्तमः। ततो गोपालतामापयतिः पूज्योऽखिलैर्यतः। यतिरासीद्धर्मजोतः सोऽभ्यासार्थं सदैव च अक्षासक्तो भवत्पश्चाद्दर्शयिष्यन् स्वशिष्टताम्। भीमसेन सधर्मार्थं शूद्रासैरन्ध्रिकाभवत्। अथा जगाममल्लकः समस्तभूमिमण्डले वरेण योजितो जयी शिवस्य सञ्जगर्ज च। तमीक्ष्य सर्वमल्लका विराटराजसंश्रयाः प्रदुद्रुवुर्भयार्दितास्तदा वदद्युधिष्ठिरः। य एष सूद आशुतन्निहत्य मल्लमोजसा यशस्तवाभिवर्धयेत् समाह्वयाद्यतन्नृप। इतीरिते समाहुतो जगादमारुतिर्वचः। प्रसादतो हरेरहन्निषूदयेद्यमल्लकम्। समस्तदेववृन्दतो महान्य एव केशवः। समस्तदेवनामवांस्तदीयभक्तितो बलम्। य एव देवनामधा इति श्रुतिर्जगादहि। महांश्च देव एष तत्समे जयं विधास्यति। युधिष्ठिराभिधश्च यो युधिष्ठिरे स्थितः सदा त्वयि स्थितस्त्वमित्यसौ सदाभिधीयते हरिः। इति ब्रुवाणो मल्लन्तमभियातो वृकोदरः। अनयत् मृत्युलोकाय बलाढ्यैरपि दुर्जयम्। एवं निवसतां तत्र पाण्डवानां महात्मनां। संवत्सरे द्विमासोऽने विजित्य दिश आगतः। कीचको मत्स्यनृपतेः श्यालो बलवतां वरः। सद्रौपदीं वीक्ष्य मनोभवार्तः सम्प्रार्थयामास तया निरस्तः। मासे गते भगिनीं स्वां सुदेष्णां सम्प्रार्थयामास तदर्थमेव। तया निषिद्धोऽपि पुनः पुनस्तां यदा ययाचेथ सा चाह कृष्णां। समानयाश्वेव सुरां मदर्थमितीरितानेति भीता वदत्सा। बलात्तया प्रेषिता तद्गृहाय यदागमत्तेन हस्ते गृहीता। विधूयतं प्राद्रवत्सा सभायै स्मृत्वादित्यस्थं वासुदेवं परेशम्। अनुद्रुत्यैनां पातयित्वा पदाससन्ताडयामास तदा रविस्थितः। नारायणो हेति नामैव रक्षोऽन्ययोजयत्तददृश्यं समागात्। वायुस्तमाविश्यतु कीचकं तन्यपातयत्तां समीक्ष्यैव भीमः।
चुकोपवृक्षं च समीक्ष्यमाणं तं वारयामास युधिष्ठिरोऽग्रजः। कृष्णारात्रौ भीमसकाशमेत्य हन्तुं पापं कीचकं प्रेरयत्तम्। भीमस्य बुद्ध्या निशिसा कीचकं च जगादगन्तुं शून्यगृहे स चागात्। तत्रैनमासाद्य च भीमसेनो विजित्य तं बाहुयुद्धे निहत्य। शिरोगुदे पाणिपादौ च तस्य प्रवेशयामास विमृद्य वीरः। अवध्यन्तन्निहतं वीक्ष्य तस्य पञ्चोत्तरं शतमेवानुजानाम्। सर्वं वराच्छङ्करस्य ह्यवध्यं सहैव कृष्णान्तेन दग्धुं बबन्ध। सानीयमाना कीचकैः सम्रुरावः श्रुत्वैव तं भीमसेनो महान्तम्। उद्धृत्य वृक्षं तेन जघान सर्वानादाय कृष्णां पुनरागाद्गृहं च। एवं यत्नात् तपसा तैरवाप्तो वरः शिवादजयत्वं रणेषु। अवध्यता चैव षडुत्तरास्ते शतं हता भीमसेनेन सङ्ख्ये। गन्धर्व इत्येव निहत्य सर्वान् मुमोद भीमो द्रौपदी चाथ कृष्णाम्। याहीत्यूचे सा सुदेष्णा भयेन त्रयोदशाहं पालयेत्याहतां सा। तदा पार्थान् प्रविचिन्त्याखिलायां पृथ्व्यां छन्नान् धार्तराष्ट्रस्य दूताः। अविज्ञाय प्रययुर्धार्तराष्ट्रमोचुर्हतं कीचकं योषिदर्थे। तेनावदद्रौपदी कारणेन दुर्योधनो निहतं कीचकं तम्। भीमेनागुस्तत्र दुर्योधनाद्या भीष्मादिभिः सह कर्णेन चैव। अग्रे ययौ तत्र योद्धुं सुशर्मा सगा विराटस्य समाजहार। श्रुत्वा विराटोऽनुयौ ससैन्यस्तं पाण्डवाश्चानुययुर्विनार्जुनम्। विजित्य सङ्ख्ये जगृहे विराटं तदा सुशर्मा तमयाद्वृकोदरः। सतस्य सेनां विनिहत्य मात्स्यं विमोच्य जग्राह सुशर्मराजम्। युधिष्ठिरो मोचयामास तं च ततो रात्रौ न्यवसन् बाह्यतस्ते। ततो परदिने सर्वे भीष्मद्रोणपुरःसराः। रहितं कीचकैर्मात्स्यं शक्यं मत्वाभिनिर्ययुः। कीचकस्य हिडिम्बस्य बककिर्मीरयोरपि। जरासन्धस्य नृपतेः कंसादीनां च सर्वशः। न बाधनाय भीष्माद्या अपि शेकुः कथञ्चन। तस्मात्ते कीचकं शान्तं श्रुत्वा मात्स्यं ययुर्युधे। यतिष्ये रक्षितुं भीमाद्धार्तराष्ट्रानिति स्वकां। सत्यां कर्तुं प्रतिज्ञां तु ययौ द्रोणः सपुत्रकः। इति मत्वा विराटस्य जगृहुर्गाः समन्ततः। तदोत्तरः सारथित्वे प्रकल्प्य पार्थं ययौ तान् निशाम्यैव भीतः। ततोऽर्जुनः सारथिं तं विधाय कृच्छ्रेण संस्थाप्य च तान् ययौ कुरून्। आदाय गाण्डीवमथध्वजं च हनूमदङ्कं सदरोग्रतोगाः। निवर्त्य युद्धाय ययौ कुरूंस्तान् जिज्ञे सर्वान् द्वैरथेनैव सक्तान्। एकीभूतान् पुनरेवानुयातान् सम्मोहनास्त्रेण विमोहयित्वा। जग्राह तेषामुत्तरीयाण्डृते तु भीष्मस्य वेदास्त्रघातं स एव। विधाय भीष्मं विरथं जगाम तदा श्रुत्वा मत्स्यपतिर्जितान् कुरून्। मुमोदपुत्रेण जिता इति स्म तदाह षण्डेन जितान् युधिष्ठिरः। तदा क्रुद्धः प्राहरत्तं विराटः सोक्षेण तद्भीमधनञ्जयाभ्याम्। श्रुतं तदा कुपितौ तौ निशाम्यन्यवारयत्तावपि धर्मसूनुः। निजस्वरूपेण समास्थितान्नो यदि स्मनासौ प्रणिपातपूर्वकम्। क्षमापयेद्वध्य इत्यात्मरूपं समास्थितास्तस्थुरथा परे दिने। तदा विराटासनमास्थितं नृपं युधिष्ठिरं वीक्ष्य विराट आह। किमेतदित्यूचिवानुत्तरोऽस्मै तान् पाण्डवान् गोग्रहणे च वृत्तम्। ततो विराटो भयकम्पिताङ्गः प्रणम्य पार्थान् शरणं जगाम। ददौ च कन्यामुत्तरां फल्गुनाय पुत्रार्थमेव प्रतिजग्राहसोऽपि।
एवं विराटं मोचयित्वैव गाश्च तमस्यन्धे कीचकान् पातयित्वा प्राप्तो धर्मस्सु महान् वायुजेन तस्यानुपार्थेन च गोविमोक्षणात् अयातयन् केशवायाथ दूतान् सहाभिमन्युः सोऽपि रामेण सार्धम् आगादनन्तानन्दचिद्वासुदेवो विवाहयामासुरथाभिमन्युम् आसीन्महानुत्सवस्तत्र तेषां दाशार्हवीरैः सह पाण्डवानां सपाञ्चालानां वासुदेवेन सार्धमज्ञातवासं समतीत्यमोदताम् दुर्योधनाद्यासूतपुत्रेण सार्धं ससौबलेया युधि पार्थपीडिताः भीष्मादिभिः सार्धमुपेत्य नागपुरं मन्त्रं मन्त्रयामासुरत्र अज्ञातवासे फल्गुनो नोद्य दृष्टस्तस्मात् पुनर्यान्तु पार्थावनाय इति ब्रुवाणानाह भीष्मोऽभ्यतीतमज्ञातवासं द्रोण आहैवमेव तयोर्वाक्यन्ते त्वनादृत्य पापावनं पार्थाः पुनरेव प्रयान्तु इति स्मदूतं प्रेषयामासुरत्र जानन्ति विप्रा इति धर्मजोऽवदत् सौरमासानुसारेण धार्तराष्ट्रा अपूर्णताम् आहुश्चान्द्रेण मासेन पूर्णः कालोऽखिलोऽप्यसौ दिनानामधिपः सूर्यः पक्षमासाब्दपश्यसि तस्मात् सौम्याब्दमेवात्र मुख्यमाहुर्मनीषिणः सौम्यं कालं ततो यज्ञे गृह्णन्ति न तु सूर्यजम् तदेतदविचार्यैव लोभाच्च धृतराष्ट्रजैः राज्यन्न दत्तं पार्थेभ्यः पार्थाः कालस्य पूर्णताम् ख्यापयन्तो विप्रवरैरुपप्लाव्यमुपाययुः स वासुदेवा अखिलैश्च यादवैः पाञ्चालमात्स्यैश्च युताः स भार्याः उपप्लाव्येते कतिचिद्दिनानि वासञ्चक्रुः कृष्णसंशिक्षितार्थाः इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये विराटपर्वकथानिरूपणं नाम त्रयोविंशोऽध्यायः। श्रीमध्वेषार्पणमस्तु।